एकादशस्कन्धः अथ द्वादशोऽध्यायः। रागं कानडा। श्रीभगवानुवाच न रोदयति मां योगो न साङ्ख्यं धर्म एव च न स्वाध्यायः तपस्त्यागः न इष्टापूर्तं न दक्षिणा व्रतानि यज्ञस्यन्दांसि तीर्थानि नियमायमाः यथा वरुन्धे सत्सङ्गः सर्वसङ्गापहो इमाम् सत्सङ्गेन हि दैतेया यातु दाना मृगा खकाः गन्धर्वाप्सरसो नागाः सिद्धाश्चारणगुह्यकाः विद्याधरा मनुष्येषु वैश्याशूद्रा स्त्रियोऽन्त्यजाः रजस्तत्प्रकृतयः तस्मिन् युगे नघ बहवो मत्पदं प्राप्ता स्वाष्ट्रकायाधवादयः वृषपर्वा बलर्वाणो मयश्चात विभीषणः सुग्रीवो हनुमान् वृक्षः गजो गृध्रो वणिक्पतः यादकुब्जा विजय गोप्यः यज्ञपत्यस्तथा परे तेनाधीतश्रुतिगणान् उपासित महत्तमाः अवरता तप्ततपसः सत्सङ्गान्माम् उपागताः केवलेन हि भावेन गोप्यो गावो नखा मृगाः तेन्ये मूढतयो नागाः सिद्धा मामीयुरञ्जसा यन्न योगेन साङ्ख्येन दानव्रततपोध्वरैः व्याख्या स्वाध्याय संन्यासैः प्राप्नुयाद्यत्नवान्नपि रामेण सार्धं मथुरां प्रणीते श्वापल्किना मन्ननु मयि अनुरक्तचित्ताः विगाढभावेन न मे वियोग तीव्रादयोन्यं ददृशु सुखाय तास्ताक्षपाप्रेष्टतमेन नीता मयैव वृन्दावनगोचरेण क्षणार्धवत्ता पुनरङ्गता सांहीना मया कल्पसमा बभूवुः ता नाविन्दन्मय्यनुषङ्गबद्धद्यस्वम् आत्मानं मदस्तथेदम् यथा समाधौ मुनयोब्धितोगे नद्यः प्रविष्टा इव नामरूपे मत्कामारमणं जारम् अस्वरूपविदो बलाः ब्रह्म मां परमं प्रापुः सङ्गाक्षसहस्रशः तस्मात् त्वम् उद्धवोत्सृज्य चोदना प्रतिचोदना प्रवृत्तं च निवृत्तं च श्रोतव्यं श्रुतमेव च मामेकमेव शरणम् आत्मानं सर्वदेहिनां याहि सर्वात्मभावेन मया स्या कुतो भयः उद्धव उवाच संशयः शृण्वतो वाचं तव योगेश्वरेश्वर न निवर्तत आत्मस्थो येन भ्राम्यति मे मनः श्रीभगवानुवाच स एष जीवो विवरः प्रसूतिः प्रायेण घोषेण गुहां प्रविष्टः मनोमयं सूक्ष्मोपेत्य रूपं मात्रा स्वरो वर्णयति स्तविष्टः यथा अनलख्ये अनिलबन्धुरूष्म बलेन दारुण्यदिमथ्यमानः अनुप्रजातो अविशा समिद्यते तथैव मे व्यक्तिरियं हि वाणी एवं गतिः कर्मगतिर्विसर्गो घ्राणो रसो दृक्स्पर्शश्रुतिश्च सङ्कल्पविज्ञानमता विमानः सूत्रं रजःसत्त्वतमो विकारः अयं हि जीवः त्रिविधब्जयोनिः अव्यक्तेको वयसा स आद्यः विशिष्टशक्तिः बहुदेव भाति बीजानि योनिं प्रतिपद्य यद्वत् यस्मिन्निदं प्रोतमशेषमूतं ततो यथा दन्तुवितानसंस्तः स ये एष संसारतरुः पुराणः कर्मात्मकः पुष्पफले प्रसूते वे अस्य बीजे शतमूलः त्रिनालः पञ्चस्कन्धः पञ्चरसः प्रसूतिः दशैकशाको द्विसुपर्णनीडः त्रिवल्कलो विपलोऽर्कः प्रविष्टः अदन्ति चैकं फलमस्य गृध्रा ग्रामे शरा एकमरण्यवासाः हंसाय एकं बहुरूपमिज्जैः पायामयं वेद वेदवेदम् एवं गुरूपासन एकभक्त्या विद्याकुटेरेण कुटारेण शितेन धीरः विदर्श्य जीवाशयमप्रमत्तः सम्पत्य चात्मानमतत्यजात्रम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे द्वादशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। प्रेमिकेन्द्र गुरुनाथ महाराज की जय।